वसुन्धरामुदाराङ्गाम् हरिणीम् निर्मालिनीम् दादान्यकरम् सिद्धिम् श्रेणसौम्याम् शुभप्रदाम् शुभवेष्टकरानन्दाम् फललक्ष्मी कुशप्रदाम् शुभामिरम्य प्राकाराम् समुद्रतनयाम् जयाम् नमो विमङ्गलाम् देवीम् विश्वलक्षसहस्रिदाम् विष्णुपत्नीम् प्रसन्नाक्षीम् नारायणधनाक्षिदाम् तारकतत्त्वम् देवीम् सर्वोपद्रवारिणीम् नवदुर्गाम् महाकालीम् ब्रह्मविष्णुशिवानिकाम् त्रिकालज्ञानसम्पन्नाम् साधुभुवनेश्वरीम् लक्ष्मीम् क्षीरसमुद्राजलयाम् श्रीरङ्गदामेश्वरीम् तादेवोतसमस्तयवनिलाम् लोकैकदेवासुराम् श्रीमन्मन्दकटाक्षरब्रह्मेन्द्रगङ्गाधराम् ताम् त्रैलोक्यविडम्बिनीम् जलदिताम् वन्दे श्रीमूर्धप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुकमलवासिनि विश्वमाताः श्रीरोदते कमलगोपनगर्भगौरी लक्ष्मीपदेशुदत्तम् शरण्ये हरे